स्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु कङ्कणबन्धनाम् ॐ जदावचनान्दाक्षायण हिरण्य स्वाहा माधवो माम् पुनातु गोविन्दाय नमः अष्टौ प्रक्षाल्यो स्वस्ति तिलकाम् हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धसरवाः स्वस्ति न पूका विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनयम् योगश्चोकरणम् चैव सर्वम् विष्णुर्वयम् जगत सूर्यः सोमोऽयमः कालो महाभूतानि पञ्च च एते शुभाशुभा प्रोक्ता कर्मणो नवसाक्षिणः कर्मणो नवसाक्षिणः अद्य पूर्वोच्चारित एवम् गुणविशेषेण विशिष्टायाम् शुभपुण्यतिथौ अस्मिन् भारतवर्षे उत्तरप्रदेशे सम्भलमण्डलान्तर्गत ऐचोडाकम्बोहस्तथावारो नक्षत्रम् विष्णुरेव च योगश्च कर्णम् चैव सर्वम् विष्णुर्वयम् जगत सूर्यः सोमोऽयमः कालो महाभूतानि पञ्च च एते शुभाशुभा प्रोक्ता कर्मणो नवसाक्षिणः कर्मणो नवसाक्षिणः अद्य पूर्वोच्चारित एवम् गुणविशेषेण विशिष्टायाम् शुभपुण्यतिथौ अस्मिन् भारतवर्षे उत्तरप्रदेशे सम्भलमण्डलान्तर्गत ऐचोडाकम्बोहस्तथावारो नक्षत्रम् विष्णुरेव च योगश्च कर्णम् चैव सर्वम् विष्णुर्वयम् जगत सूर्यः सोमोऽयमः कालो महाभूतानि पञ्च च